पाहिमाग्ने विप्रहे मा हिगंसेः नमः संभवे तमयो भवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च ओम नमो भगवते रुद्राय ॐ जंघस्थाने रुद्राय नमः ओम भूर्भुवः ओम महः नमः संभवे तमयो भवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च अहिरसे उद्निया रौद्रणरेकेन पाहिमाग्ने मा हिगं से नमः संभवे तमयो भवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च ओम भूर्भुवः स्वः अहः ओम पादस्थाने रुद्राय नमः अधातः चतुर्योन्यासः